अभित्यं सुवानो अर्ष अभित्यं पूर्व्यम् अर्ष पवित्रे पूर्वन्त्यमभि पवित्रे अर्ष सुवानः अभित्यं सुवानो अर्ष त्यं पूर्व्यम् अर्ष पवित्रे पूर्व्यं मदं पवित्र मदं पूर्व्यन्त्यमभि पवित्रे अर्ष सुवानः अभित्यं सुवानो अर्ष अर्ष पवित्रे अर्ष पवित्रे पूर्व्यं मदं पवित्र मदमिति मदं श्रवयति श्रवाः रुजन्ति योषाणः क्रीडन्तम् अद्यामि वयं योषाणो रुजन्ति यद्यामिव रुजन्ति योषाणः अद्यामिव वाजिनं योषाणो दश वाजनमद्यामि वयं दश योषाणो मृजन्ति यमद्यामिव मृजन्ति योषाणः अद्यामिव वाजिनं योषाणो दश अद्यामिवेति अविं यमद्यामिव दशेति दश वाजिनमिति वाजिनम् धर्मन्नृतस्य इन्दवो सृग्रं नृतस्य धर्मन् सृग्रमिन्दवः धर्मन्नृतस्य इन्दवः पथा नृतस्य सुश्रियाः पथेन्दवो सृग्रं सुश्रिया ऋतस्य धर्मन् असृग्रमिन्दवः धर्मन्नृतस्य इन्दवः पथा ऋतस्य सुश्रियाः पथेति पथा सुश्रिय इति सुश्रियाः